भारत यात्रारतः नेपाल देशस्य प्रधानमंत्री शेर बहादुर देउबा अद्य करिष्यति वाराणसी यात्राम। प्रधानमंत्रिणा मोदिना नेपाल प्रधानमंत्रिणा च उभयोः देशयोः मध्ये सहयोग प्रगतेः समीक्षा विहिता। मोदिना उक्तं यत् देशद्वयस्य मध्ये प्रगाढ सम्बन्धाः सन्ति विश्वस्मिन् उदाहरणरूपाः। तुर्कमेनिस्तान यात्रायाः अन्तिम दिने राष्ट्रपति रामनाथ कोविंदः अद्य नागरिक स्मारकस्य यात्रां करिष्यति। महात्मा गांधिनः प्रतिमायां पुष्पांजलिम् अर्पयिष्यति। योग कार्यक्रमे अपि सहभागी भविष्यति। सहैव इंस्टीट्यूट ऑफ इंटरनेशनल रिलेशंस इत्यत्र अपि दास्यति व्याख्यानम्। पाकिस्तानस्य प्रधानमंत्री इमरान खानः अद्य राष्ट्रीय असेंबली मध्ये अविश्वास प्रस्तावस्य सामुख्यं करिष्यति। पाकिस्तान प्रधानमंत्री पुनः उक्तवान् यत् तं पदात् अपसारयितुं अमेरिका करोति षड्यंत्रम्। अशेष देशे रमजान मासः अद्य आरब्धः। उपराष्ट्रपतिः प्रधानमंत्री च रमजानस्य शुभकामनाः दत्तवन्तौ। प्रधानमंत्री श्री नरेन्द्र मोदी उक्तवान् यत् पवित्र मासः समाजे शान्ति सौहार्द करुणानां भावनाः प्रसारयिष्यति। ऐषमः आईपीएल क्रिकेट स्पर्धा श्रृंखलायाम् अद्य चेन्नई सुपर किंग्स दलस्य पंजाब किंग्स दलस्य च मध्ये भविष्यति द्वन्द्वम्। अपरत्र च गुजरात टाइटन्स दलेन राजस्थान रॉयल्स दलेन च विजिते स्पर्धे। गुजरातेन प्रतियोगितायां निरन्तरं स्पर्धा द्वयी विजिता। आईसीसी महिला विश्व चषके ऑस्ट्रेलिया देशस्य इंग्लैंड देशस्य च मध्ये अन्त्यचक्रीया स्पर्धा प्रवर्तत। इंग्लैंड दलेन प्रथमतया क्रीडनम् आरब्धम्। अभिवादये, अहमस्मि सुनीलः जोशी, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। दिल्ली स्थित हैदराबाद हाउस भवने प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः नेपालस्य प्रधानमन्त्रिणः शेर बहादुर देउबा वर्यस्य च मध्ये शिष्टमण्डलस्तरीय मन्त्रणा जाता। उभाभ्याम् अपि नेतृभ्यां संयुक्तरूपेण भारतीयानुदानेन विनिर्मित जयनगर कुर्था ट्रेनसेवायाः उद्घाटनं कृतम्। प्रथमस्य चरणस्य अन्तर्गतम् आहत्य 10.9 किलोमीटर मितः सुदीर्घः रेल मार्गपट्टिकाखण्डः ब्रॉडगेज इति विनिर्मितः अस्ति। आदौ अत्र नैरोगेज इति पट्टिका आसीत्। प्रायः 6 वर्षाणाम् अपि अधिकसमयानन्तरम् अस्मिन् खण्डे पुनः रेलयानस्य प्रवर्तनम् अस्ति जातम्। एषा रेलपट्टिका जनकपुरेण सह संयुक्ता अस्ति। गमनागमनं सुगमं कर्तुम् उभयोः देशयोः सांस्कृतिकसम्बन्धान् सुदृढीकर्तुं च उपयुक्ता भविष्यति। नेतृद्वयस्य मध्ये कतिपय अन्यविषयेषु अपि व्यापकचर्चा जाता। हमने अपने सहयोग के विभिन्न पहलुओं पर चर्चा की, विभिन्न प्रोजेक्ट्स की प्रगति की समीक्षा की और भविष्य की रूपरेखा पर भी विचार विमर्श किया। प्रधानमंत्री देउबा जी और मैंने व्यापार और सभी प्रकार से क्रॉस बॉर्डर कनेक्टिविटी, उस इनिशिएटिव्स को प्राथमिकता देने पर भी सहमति जताई। जयनगर कुर्था रेल लाइन की शुरुआत इसी का एक भाग है। राष्ट्रपतिः श्रीरामनाथ कोविन्दः तुर्कमेनिस्तानस्य यात्रावसरे तत्रत्यां राजधान्याम् असगावत्नगर्याम् आईटीईसी आईसीसीआर हिन्दी अध्ययनस्य तुर्कमेनिस्तानदेशे भारतस्य मित्रस्य च प्रतिनिधिभिः साकं सम्भाषणम् आचरितवान्। अस्मिन् अवसरे राष्ट्रपतिः भारतस्य वसुधैव कुटुम्बकम् इति विचारधारायाः उल्लेखं कुर्वन् उक्तवान् यत् भारतं तुर्कमेनिस्तानदेशस्य जनेभ्यः प्राविधिक सांस्कृतिक आदान प्रदानयोः अन्तर्गतं छात्रवृत्ति प्रदाने हिंदी भाषायाः शिक्षा प्रदाने च कार्यं कुरुते। साकमेव एषः उक्तवान् यत् तुर्कमेनिस्तान देशे भारतस्य एतानि मित्राणि उभयोः देशयोः मध्ये सुदृढ सहयोग संवर्धने कार्यं करिष्यन्ति। In accordance with our belief that the whole world is one family, India has always
has always been willing to share its experience and expertise with countries of the world, especially the developing world. I am happy to learn that over 400 Turkmen citizens have so far benefited from ITEC courses since 1993. Every year we offer around 20 scholarships to students from Turkmenistan, and so far more than 300 Turkmen students have been supported by ICCR under its cultural exchange program and general scholarship scheme. यह एकस्मिन् आभासीय कार्यक्रमे भारत ऑस्ट्रेलिया आर्थिक सहयोग व्यापार संधो ECTA इत्यस्मिन् हस्ताक्षराणि जातानि। अस्मिन् अवसरे प्रधानमंत्री श्री नरेंद्र मोदी उभयोः देशयोः मित्रतां श्लाघितवान्। तत्रैव ऑस्ट्रेलियायाः प्रधानमंत्री स्कॉट मॉरिसनः भारतं विश्वसनीय सहयोगी अस्ति इति उक्तवान्। अमुना संधिना उभयोः देशयोः मध्ये आर्थिक संबंधेषु एकस्य बृहद् उत्थानस्य संभावना अस्ति। इस समझौते के आधार पर हम साथ मिलकर सप्लाई चेन्स की रेजिलियंस बढ़ाने और इंडो पैसिफिक क्षेत्र की स्टेबिलिटी में भी योगदान कर पाएंगे। फ्रेंड्स, पीपल टू पीपल ये रिश्ते भारत ऑस्ट्रेलिया मित्रता का महत्वपूर्ण स्तंभ है। यह एग्रीमेंट हमारे बीच स्टूडेंट्स, प्रोफेशनल्स और पर्यटकों का आदान प्रदान आसान बनाएगा, जिससे ये संबंध और मजबूत होंगे। That the pace and scale of our cooperation since we announced our comprehensive strategic partnership has been remarkable. Some 282 million in new initiatives that my government has announced, including at the summit, which will drive our expanding cooperation. This is the single largest Australian government investment in our relationship with India, but it won't be the last. आर्थिक सहयोगस्य व्यापार संधेश्च पश्चात् केन्द्रीय वाणिज्य मंत्री पीयूष गोयलः आशां प्रकटितवान् यत् शीघ्रम् एव उभयोः देशयोः मध्ये व्यापक आर्थिक संधेः अनन्तरं मुक्त व्यापार संधिः अपि भविष्यति। The Indus ETA would remove barriers to trade and will open a plethora of opportunities in both goods and services for both nations. It is expected that the bilateral trade would go from the existing $27 billion to nearly $45 to $50 billion over the next 5 years. There is huge potential in areas like textiles, pharmaceuticals, hospitality, gem and jewelry, and IT, amongst others, creating huge employment in both countries. I am confident that this multifaceted and forward-looking Indus Ekta will take our ties to greater heights. केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः चंडीगढ़ नगरे कॉर्पोरेट एडवाइजरी बोर्ड इति सम्मेलनं संबोधयन् उक्तवान् यत् पर्यावरणस्य चिन्तां विनैव विहितः विकासः दीर्घकालिकः नैव भवितुं शक्नोति। सहैव एषः उक्तवान् यत् संयुक्त राष्ट्रं सतत विकास लक्ष्य समानताः प्रति जलवायु न्यायं प्रति च अस्माकं प्रयासानां पुष्टिं कुर्वन्ति। स्वाधीनतायाः अमृत महोत्सवस्य अन्तर्गतम् अस्य कार्यक्रमस्य आयोजनं कृतम् आसीत्। कार्यक्रमं संबोधयन् अनुराग सिंह ठाकुरः उक्तवान् यत् विगत कतिपय वर्षेभ्यः भारतेन नवीकरणीय ऊर्जा क्षेत्रे अतीव प्रगतिः कृता अस्ति। सम्प्रति भारतं सौरऊर्जा उत्पादने विश्वस्य पञ्चमः बृहत्तमः देशः जातः अस्ति। इंडिया अंडर द एबल लीडरशिप ऑफ प्राइम मिनिस्टर मोदी हैज एनविजन्ड अ क्लियर ट्रैजेक्टरी टू लीड द वर्ल्ड बेस्ड ऑन आवर लॉन्ग हिस्ट्री and tradition of harmonious coexistence between the man and the nature. Respect for nature is an integral part of our value system. Our programs and initiatives for modern India are based on our futuristic outlook with a firm fundamental framework. Growth without concern for environment is not sustainable
and growth without equity is not worth sustaining. The UN Sustainable Development Goals reaffirmed our ongoing initiatives on the path of equality, equity and climate justice. अद्य रक्षा चिकित्सा सेवा निज अष्टपंचाशद उत्तर द्विशततमं स्थापना दिवसं परिपालयति। एतस्मिन् अवसरे रक्षा चिकित्सा सेवायाः महानिदेशकः सर्जन वाइस एडमिरल रजत दत्तः उक्तवान् यत् रक्षा चिकित्सा सेवायां महिलानां उत्तरदायित्वं विवर्ध्य एकविंशत्युत्तर द्विसहस्रतमे वर्षे फ्रंटलाइन इति प्रथम पंक्तेय विमानेषु महिला चिकित्सा कर्मकरीणां नियुक्तिः प्रथमवारं विहिता आसीत्। एतेन सहैव रक्षा चिकित्सा सेवा भारतस्य अंतरिक्ष सेवा कार्यक्रमस्य गगनयानस्य कृते अंतरिक्ष यात्रिणां चयने प्रशिक्षणे च तीव्रगत्या कार्यं करोति। अरुणाचल प्रदेशस्य सियांग जनपदे डुपु ग्रामस्य निकटे अतिवृष्टि कारणेन संजाते भूस्खलने आलो मेचुका मार्गः अवरुद्धः अभवत्। विगत कतिपय दिनेभ्यः जायमानेन अतिवृष्टि कारणेन तत्र जनपदे अन्य मार्गाणां स्थितिः अपि दुष्प्रभाविता अस्ति। अतिवृष्टि कारणेन जातेन भूस्खलनेन जनानां गमनागमने काठिन्यं जायते। संस्कृत चलचित्र जगति एकचक्रम नामकं संस्कृत कथा चित्रं सांप्रतं जनानां मनः कुतूहलं संवर्धयति चलचित्रमिदं द्रष्टुम्। के सुचेंद्र प्रसादेन निर्देशितं इदं संस्कृत चलचित्रं विदुषा वैयाकरणेन नडहल्ली रंगनाथ शर्मणा अस्ति प्रणीतम्। अस्य कथानकं काव्योद्यानम् इति पुस्तकात् गृहीतम् अस्ति। संपूर्णं कथानकं महाभारतं आधृत्य वर्तते यत्र पांडवानां वनवासकालः प्रस्तुतः। दैवं पृष्ठतः कृत्वा पौरुषमाश्रयन्ते। जम्मू कश्मीरस्य बारामूला क्षेत्र सुरक्षा बलैः जैश ए मोहम्मद इत्यातंक संघटनस्य सत्यं बकासुरस्य भक्षो भविष्यामि। कौन त्वां पुत्रौ च पालयिष्यति? स्त्रीति मन्यमानः सानुकम्पो भूत्वा सदैत्यो मां विसृजेदपि। अहमेव यास्यामि राक्षसनिकटम्। सद्य एव कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन रजत महोत्सवान्तर्गतं प्रमुख स्वामी शताब्द महोत्सवान्तर्गतं च भाष्योत्सव इति राष्ट्रिया संगोष्ठी आयोजिता। संगोष्ठ्याम् अस्याम् द्वैताद्वैत विशिष्टाद्वैतादि विद्वद्भिः अक्षर पुरुषोत्तम सिद्धांत स्वरूपा दार्शनिकी मीमांसा प्रस्तुता। अवसरे अस्मिन् प्रसिद्धेन प्रस्थानत्रयीकारेण संस्कृत विदुषा भद्रेशदास स्वामिना अक्षर पुरुषोत्तम दर्शनस्य भव्यं स्वरूपं विदुषां अनुसंधातृणां छात्राणां च समक्षं प्रस्तुतम्। ऐषमः आईपीएल क्रिकेट स्पर्धा श्रृंखलायाम् अद्य चेन्नई सुपर किंग्स दलस्य पंजाब किंग्स दलस्य च मध्ये भविष्यति द्वंद्वम्। अपरत्र च गुजरात टाइटन्स दलेन राजस्थान रॉयल्स दलेन च विजिते स्पर्धे गुजरातेन प्रतियोगितायां निरंतरं स्पर्धाद्वयी विजिता। आईसीसी महिला विश्व चषके ऑस्ट्रेलिया देशस्य इंग्लैंड देशस्य च मध्ये अंत्यचक्रीया स्पर्धा प्रवर्तते। अधुना इंग्लैंड दलेन प्रथमतया क्रीडनम् आरब्धमस्ति। अशेष देशे रमजान मास अद्य आरब्ध। उपराष्ट्रपतिः प्रधानमंत्री च रमजानस्य शुभकामनाः दत्तवन्तौ। प्रधानमंत्री श्री नरेन्द्र मोदी उक्तवान् यत् पवित्र मासः समाजे शांति सौहार्द करुणानां भावनाः प्रसारयिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।